मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। संस्कृतं भारतम् आमुखपटले अन्तर्जालमाध्यमेन सम्बद्धान् विदुषः प्रणिपत्य पुनरद्य पाठः आरभ्यते। भवद्भिः सर्वैः ज्ञातम् अस्माभिः इदानीं प्रौढमनोरमायाः कारकप्रकरणमधिकृत्य अध्यापनं क्रियते। तत्रापि कर्मणि द्वितीया इत्यस्य प्रसङ्गे यदुदाहरणं तदुदाहरणव्याजेन शाब्दबोधप्रक्रिया इदानीं विचार्यते। मूले भट्टोजीदीक्षितेन प्रतिपादितं हरिं भजतीत्यत्र तद्विशिष्टं भजनमिति वाक्यार्थः। अर्थात व्यापार मुख्य विशेष्यकः शाब्दबोधः कर्तृप्रत्ययस्थले प्राचां वैयाकरणानां नये भवति। हरि सेव्यते इत्यत्रापि एवमेव इत्यस्य व्याख्यानं तन्मते व्यापार मुख्य विशेष्यकः एव शाब्दबोधः। अर्थात आख्यातस्थले तिङन्तस्थले कर्तृप्रत्ययस्थलं भवेत् कर्मप्रत्ययस्थलं वा भवेत् उभयत्रापि व्यापार मुख्य विशेष्यकः शाब्दबोधः तैः अङ्गीक्रियते। तत्र प्रमाणं दत्तं रूपकसूत्रस्थं भाष्यं क्रियाप्रधानम् आख्यातं। तैस्तावत् प्राचीनैः अत्र भाष्ये क्रियापदेन व्यापारः अङ्गीकृतः। तत्रैव तस्य पदस्य प्रसिद्धिः। पुनः यास्कवचनमपि तत्र प्रमाणं दत्तं भावप्रधानम् आख्यातं सत्त्वप्रधानानि नामानि। तत्रापि भावः धात्वर्थव्यापारः। उभाभ्यां प्रमाणाभ्यां तत्र आख्यातस्थले प्राचीनैः वैयाकरणैः व्यापार मुख्य विशेष्यकः शाब्दबोधः अङ्गीकृतः। अन्याः युक्तयः अपि तत्र प्रदर्शिताः। यथा पाचको व्रजति इत्यस्य एकवाक्यत्वं तथा पचति व्रजति इत्यादीनाम् एकवाक्यत्वाभावः अपि तत्र गमकः व्यापार मुख्य विशेष्यक शाब्दबोधे। अग्रेपि अन्यानि प्रमाणानि दीयन्ते। ततः पूर्वम् अस्माभिः आरब्धं शब्दरत्नग्रन्थः। तत्र शब्दरत्नकारः हरिदीक्षितः स्वमते तं मूलग्रन्थम् आनयति। यद्यपि मूलकृता एवमेव इत्युक्तं तेन मौलप्रयोगेण ज्ञायते यत् कर्तृप्रत्ययस्थले यथा व्यापार मुख्य विशेष्यकः शाब्दबोधः तथैव कर्मप्रत्ययस्थलेपि व्यापार मुख्य विशेष्यकः शाब्दबोधः जायते इति स्वरस्तः प्रतीयते। किन्तु तथा मूलकारस्य अभिप्रायः नास्ति इति ब्रुवाणः इदानीं व्याचष्टे एवमेव इति पदस्य अर्थम्। हरिदीक्षितः वदति एवमेव इत्यस्य अभिप्रायः वर्तते धात्वर्थः एव विशेष्यः। अर्थात कर्तृप्रत्ययस्थले कर्मप्रत्ययस्थले भेदः अस्ति तथापि धात्वर्थः एव विशेष्यः उभयत्रापि भवति। धात्वर्थौ द्वौ वर्तेते भवद्भिः ज्ञायते फलं व्यापारः। तत्र हरिदीक्षितस्य अभिप्रायः वर्तते कर्तृप्रत्ययस्थले हरिं भजतीत्यत्र व्यापार मुख्य विशेष्यकः शाब्दबोधः व्यापारः धात्वर्थः। अतः अत्र धात्वर्थ मुख्य विशेष्यकः वर्तते। एवमेव हरि सेव्यते इत्यत्र धात्वर्थः एव विशेष्यः। अर्थात व्यापारस्य तत्र विशेष्यता नास्ति किन्तु धात्वर्थस्य विशेष्यता तु वर्तते। अत्र कर्मप्रत्ययस्थले यस्य विशेष्यत्वम् उच्यते तद्भवति फलम्। अर्थात कर्मप्रत्ययस्थले तिङन्ते नव्यैः फलमुख्य विशेष्यकः शाब्दबोधः अंगीक्रियते। अतएव एवमेव इति पदस्य व्याख्यानं
हरिदीक्षितेन कृतं वर्तते धात्वर्थः एव विशेष्यः। अत्र एव पदेन कर्म प्रत्ययस्थले व्यापार मुख्य विशेष्यकस्य शाब्दबोधस्य व्यावृत्तिः पुनश्च मीमांसकानां भावना मुख्य विशेष्यकः शाब्दबोधः तस्यापि व्यावृत्तिः पुनश्च नैयायिकानां प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः तस्यापि व्यावृत्तिः। अतएव धात्वर्थ एव विशेष्यः इति पद प्रयुक्तम्। अतः एव पदेन एतेषां मतानां व्यावृत्तिः हरिदीक्षितेन कृता वर्तते। एवञ्च हरिं भजतीत्यत्र व्यापार मुख्य विशेष्यकः शाब्दबोधः किन्तु हरि सेव्यते इत्यत्र फल मुख्य विशेष्यकः शाब्दबोधः। अस्माभिः शाब्दबोधः प्रदर्शितः। एकम् अन्यद् वाक्यं प्रसिद्धं वाक्यमधिकृत्य पुनरपि नव्यदृष्ट्या शाब्दबोध प्रक्रिया अस्माभिः प्रदर्श्यते। अनन्तरम् अग्रे गच्छामः। यथा चैत्रः तण्डुलं पचति, अत्र कर्तृप्रत्ययस्थलं तद् ज्ञायतेव भवता। अत्र नव्यानां प्राचां कश्चन विवादो नास्ति। अत्र विक्लित्तिजनकस्य व्यापारस्य धात्वर्थस्य मुख्यं विशेष्यत्वम् अंगीक्रियते, मुख्य विशेष्यता अंगीक्रियते। शाब्दबोधः यथा हरिं भजतीति वाक्यस्य तथा अत्रापि शाब्दबोधः प्रतिपादनीयः। तथापि अहम् एकवारं वदामि, चैत्रः तण्डुलं पचतीति वाक्यात् प्राचां नव्यानाम् उभयेषाम् एकविधः शाब्दबोधः। सच शाब्दबोधः एकत्व विशिष्टः यः चैत्रः, तदभिन्नः एकत्व विशिष्टः यः कर्ता, तद्वृत्तिः वर्तमान काल वृत्तिः एकत्व विशिष्ट तण्डुलाभिन्नं यत्कर्म तद्वृत्तिः या विक्लित्तिः तज्जनकः व्यापारः एवं विधः व्यापार मुख्य विशेष्यकः शाब्दबोधः उभयेषां वर्तते। किन्तु चैत्रेण तण्डुलः पच्यते इत्यत्र अस्माभिः तत्र नव्यैः फलमुख्य विशेष्यकः शाब्दबोधः अंगीक्रियते। फलमुख्य विशेष्यकः शाब्दबोधः कथं भवति तदर्थं गतदिने अस्माभिः प्रतिपादितं तदपि पश्यतु। चैत्रेण इत्यत्र पदद्वयं, चैत्रेति प्रातिपदिकं टा इति विभक्तिः। तत्र टा प्रत्यार्थः एकत्वं कर्ता, एकत्वं प्रकृत्यर्थे विशेषणम्, एवञ्च एकत्व विशिष्टः चैत्रः। पुनः चैत्र पदार्थः टा प्रत्यार्थे कर्तरि अभेदेन विशेषणम्, एवञ्च एकत्व विशिष्ट चैत्राभिन्नः यः कर्ता, तस्य टा प्रत्यार्थस्य कर्तुः वृत्तित्व संबंधेन पच धात्वर्थे विशेषणीभूते व्यापारे अन्वयः भवति। एवञ्च एकत्व विशिष्ट चैत्राभिन्नः यः कर्ता तद्वृत्ति व्यापारः। पुनः तस्मिन्नेव विशेषणीभूते व्यापारे वर्तमान कालस्यापि अन्वयः। पुनः तस्य व्यापारस्य जन्यत्व संबंधेन विक्लितौ अन्वयः वर्तते। यद्यपि नव्यानां मते अन्वयः नास्ति, वस्तुतः व्यापार विशिष्टा विक्लितिः पचधातुवाच्या। तत्र एकदेशे व्यापारे टा प्रत्यार्थस्य कर्तुः वृत्तित्व संबंधेन अन्वयः, वर्तमान कालस्यापि तत्रैव व्यापारे अन्वयः। पुनः इदानीं पच्यते इत्यत्र ते प्रत्ययेन कर्मकारकम् उक्तम्, एकत्वञ्च उक्तम्। अतः एकत्वस्य तस्मिन् ते प्रत्यार्थे कर्मणि अन्वयः भवति। एवञ्च एकत्व विशिष्टं कर्म, पुनश्च एकत्व विशिष्टे कर्मणि तण्डुल पदार्थस्य अभेदेन अन्वयः। तण्डुलः इत्यत्रापि सुपदेन एकत्वमुच्यते, तच्च एकत्वं प्रकारतया तण्डुल पदार्थे अन्वेति। एवञ्च
एकत्व विशिष्टः तण्डुलः तस्य तण्डुलस्य अभेदेन एकत्व विशिष्टे कर्मणि अन्वयः कर्मणश्च पुनः वृत्तित्व संबंधेन धात्वर्थ प्रधानीभूते विक्लित्ति पदार्थे अन्वयः आहत्य इदानीं शाब्दबोधः नव्यानां मते भवति एकत्व विशिष्ट चैत्राभिन्न कर्तृवृत्ति वर्तमान कालिक व्यापार जन्या एकत्व विशिष्ट तण्डुलाभिन्नम एकत्व विशिष्टम यत्कर्म तद्वृत्ति विक्लिति एवंच विक्लिति मुख्य विशेष्यकः फल मुख्य विशेष्यकः शाब्दबोधः अत्र जायते। एवमेव सर्वत्र वाक्येषु कर्तृप्रत्ययस्थले व्यापार मुख्य विशेष्यकः शाब्दबोधः कर्म प्रत्ययस्थले फल मुख्य विशेष्यकः शाब्दबोधः नव्यानां मतेन जायते। अतएव इदानीं शब्दरत्नकारः वदति व्यापार मुख्य विशेष्यकः इति न अपितु एवमेव अर्थात धात्वर्थ एव विशेष्यः धात्वर्थ मुख्य विशेष्यकः क्वचित् क्वचित् क्रिया मुख्य विशेष्यकः इदमपि पदं दीयते अर्थात क्रियापदेन फलं व्यापारः उभौ प्रतिपाद्यते इति सर्वेषां भवतां विदितचरम्। अतः धात्वर्थ मुख्य विशेष्यकः क्रिया मुख्य विशेष्यकः शाब्दबोधः तिगन्तस्थले नव्यैः वैयाकरणैः अङ्गीक्रियते। तत्र वदति अग्रे इयांस्तु विशेषः तत्र इदानीं प्राचीनैः वैयाकरणैः यः शाब्दबोधः अङ्गीकृतः यन्मतम् अङ्गीकृतं तदपेक्षया अत्र किं वैलक्षण्यं तदा वदति यान् विशेषः कः विशेषः तत्र धात्वर्थे अंशद्वयं कल्पितं प्रतीयते अपि तत्र फलमपि धात्वर्थः व्यापारोऽपि धात्वर्थः अतः धात्वर्थस्य अंशद्वौ वर्तेते एकस्तावत् फलांशः द्वितीयस्तावत् व्यापारांशः कर्तृप्रत्ययस्थले व्यापारांशस्य मुख्य विशेष्यता कर्म प्रत्ययस्थले फलांशस्य मुख्य विशेष्यता इमौ द्वौ अपि अर्थौ धात्वर्थौ अतः फलस्य प्राधान्यम् अङ्गीक्रियतां व्यापारस्य वा प्राधान्यम् अङ्गीक्रियतां तत्र धात्वर्थ मुख्य विशेष्यकः शाब्दबोधः भवति। अतः वस्तुतः प्राचीनैः यत् प्रतिपादितं तद्भाष्य विरुद्धम् इति मन्वानः इदानीं ग्रन्थकारः टीकाकारः हरिदीक्षितः तत्र वदति धात्वर्थ मुख्य विशेष्यकः अतएव वदति अग्रे इयांस्तु विशेषः तत्र फलांशो विशेष्यः कर्तरि तु व्यापारांशः इति विशेषः। किन्तु यद्यपि एवं व्याख्यानं हरिदीक्षितेन कृतम् अनेन भाति तत्र एकः अंशः इति कथनापेक्षया इदं वक्तव्यं किं वक्तव्यं धातोः तन्मते अर्थद्वयं फल विशिष्टः व्यापारः एकः अर्थः व्यापार विशिष्टं फलं द्वितीयः अर्थः। अतः सुस्पष्टतया एवं वक्तुं शक्यते कर्तृतिङ् संविभ्यारे तत्र धात्वर्थः फल विशिष्टः व्यापारः विशेष्यः भवति कर्म प्रत्यय संविभ्यारे अस्माभिः धात्वर्थस्य व्यापार विशिष्टस्य फलस्य विशेष्यत्वम् अङ्गीक्रियते। इदमेव अग्रे स्पष्टयति अपि टीकायां भैरवी टीकायाम् इदमेव व्याख्यानं कृतं भवन्तः पश्यन्तु सः वदति कर्तृप्रत्यय संविभ्यारात् तत्र फल प्रकारक व्यापार विशेष्यकः बोधः यदा कर्म प्रत्यय संविभ्यारः तदा व्यापार प्रकारक फल विशेष्यकः बोधः अर्थात एकत्र फल विशिष्टस्य व्यापारस्य विशेष्यत्वम् अपरत्र कर्मणि प्रत्यये व्यापार विशिष्टस्य फलस्य मुख्य विशेष्यत्वम् अङ्गीक्रियते नव्यैः। इदानीं महान् कश्चन विषयः अत्र आरभ्यते।
यद्यपि अत्र बहवः विचाराः सर्वैः बहुकालादेव प्रस्तुताः, किञ्चित् नूतनं मया नोच्यते, किन्तु टीकाकृतिभिः व्याख्याकृतिभिः यत्किमपि प्रतिपादितं तस्य को अभिप्रायः तम अभिप्रायं वक्तुम् अहम् आरभे। इदानीं भवद्भिः ज्ञातं प्राचीनैः कर्तृप्रत्ययस्थले कर्मप्रत्ययस्थले उभयत्रापि व्यापारमुख्यविशेषकः शाब्दबोधः अङ्गीकृतः। नव्यैस्तावत् भेदः कृतः। कर्तृप्रत्ययस्थले व्यापारमुख्यविशेषकः शाब्दबोधः, किन्तु कर्मप्रत्ययस्थले फलमुख्यविशेषकः शाब्दबोधः। तत्र प्रमाणं किम्? ईदृशः भेदः कथं कल्पयितुं शक्यते इत्यत्र मानं प्रदर्शयति नव्यः हरिदीक्षितः। स वदति, यदि एवं न स्यात् तर्हि सुप आत्मनः क्यच् इति सूत्रस्थं भाष्यं विरुध्येत। तद्भाष्य पर्यालोचनेन इदं ज्ञायते कर्तृप्रत्ययस्थलापेक्षया कर्मप्रत्ययस्थले कश्चन विशेषः किमपि वैशिष्ट्यं वर्तते। तत्रत्यं किं भाष्यं, तेन भाष्येन कथं फलमुख्यविशेषकः शाब्दबोधः कर्मप्रत्ययस्थले जायते इति वयं पश्यामः। तत्रत्यं भाष्यम् अत्र हरिदीक्षितेन दत्तं। भवद्भिरपि तत्रत्यं भाष्यम् अवश्यं द्रष्टव्यं। यद्यपि तत्र भाष्यं भिन्नं वर्तते, यादृशी आनुपूर्वी हरिदीक्षितेन भाष्यस्य दत्ता तादृशी आनुपूर्वी भाष्ये नास्ति, किन्तु अभिप्रायः स एव वर्तते। हेतुः यः अत्र प्रदत्तः भाष्यस्य हेतुः वस्तुतः स हेतुः कंठरवेण नागेशेन उद्योते प्रतिपादितः। तथापि किं भाष्ये अस्ति इदानीं नव्याः वदन्ति। अत्र पंक्तौ वर्तते अतएव इत्यस्य व्याख्यानं कर्मप्रत्ययस्थले फलमुख्यविशेषकस्य शाब्दबोधस्य अंगीकारादेव। अर्थात कर्मप्रत्ययस्थले व्यापारमुख्यविशेषकः शाब्दबोधः नाङ्गीक्रियते, अपितु फलमुख्यविशेषकः शाब्दबोधः अंगीक्रियते। अतएव सुप आत्मनः क्यच् इति सूत्रस्थं भाष्यं संगतं भवति। तच्च भाष्यम् इदं वर्तते। भवन्तः सर्वेपि जानन्ति वाक्यचतुष्टयं वा अस्मिन् सन्दर्भे अवश्यं पर्यालोचनीयं। सर्वादौ तद्भाष्यं श्रोतव्यं। भाष्यमस्ति, भाष्यम् इष्यते पुत्र इत्यर्थे पुत्र्यतिथि न प्रयोगो भिन्नार्थत्वात्। इयं भाष्य पंक्तिर्नास्ति, किन्तु भाष्ये यद् वर्णितं तद् अभिप्राय बोधकम् इदं वाक्यं। यतोहि अत्र भाष्यमपि मम पार्श्वे वर्तते, भाष्यमपि भवतां कृते अत्र श्रावयामि। भाष्ये वर्तते, अथ इह क्यचा भवितव्यम्, इष्टः पुत्रः इष्यते पुत्रः इदं वर्तते। भिन्नार्थत्वात् इति यत् उक्तमत्र तत्तु उद्योते वर्तते, किन्तु भाष्यस्य स एव अभिप्रायः। अतः वक्तुं शक्यते भाष्ये एवं वर्णितं, किन्तु एवं आनुपूर्विका भाष्ये पंक्तिर्नास्ति। तथापि अभिप्रायः स एव। अस्तु, भाष्ये किमुक्तम्? इष्यते पुत्रः इत्यर्थे पुत्र्यतिथि प्रयोगः न भवति भिन्नार्थत्वात् इति पंक्ति वर्तते। अस्य अयम् अभिप्रायः पुत्रम् इच्छति इति विग्रहः यदा भवति तदा कर्मवाचकात् समर्थात् पुत्र अम् इति सुबन्तात् इच्छार्थे क्यच् प्रत्ययः भवति। यदा क्यच् भवति तदा पुत्र अम् क्यच् अनुबन्धलोपे इदानीं पुत्र अम् य इति स्थितिः। अनन्तरं स्नाद्यन्ता धातवः इत्यनेन धातु संज्ञायां विभक्ति लुकी पुत्र य इति स्थितिः।
पुनः इत्वं दीर्घः अनन्तरञ्च पुत्रीय इति धातुस्वरूपं जायते। पुत्रीय इति धातुः अत्र अकर्मकः वर्तते। अकर्मकत्वात् अत्र कर्तरि भावे च लकाराः भवन्ति, कर्मणि लकाराः न भवन्ति। अतएव कर्तरि यदा भवति तदा पुत्रीयत इति प्रयोगः, यदा च भावे तदा पुत्रीयते इत्येवं रूपेण प्रयोगः स्यात्। यतो हि पुत्रीय इति धातुः तस्मात् भावे यदा लकारः तदा आत्मनेपदम्। पुत्रीयते यकि अतो लोपः इत्यनेन अकार लोपे पुत्रीयते पुत्रीयते एवं प्रकारेण यकारद्वय घटितं रूपं भवेत्। अस्तु, इदानीं भावस्य प्रयोजनं नास्ति, किन्तु अत्र पुत्रीय धातुः यतः अकर्मकः अतः अकर्मकात् अस्मात् धातोः तत्र कर्तरि भावे लकारः भवति, कर्मणि लकारः न भवति। भवद्भिः ज्ञायते सकर्मकात् धातोः कर्मणि लकारः। कथम अकर्मकत्वम्? अकर्मकत्वम् एवमस्ति, यद्यपि पुत्रीय इत्यत्र पुत्रकर्मिका इच्छा, पुत्रकर्मेच्छा, पुत्रविषयिणी इच्छा, तत्र पुत्ररूपं कर्म विद्यते, किन्तु तच्च कर्म पुत्ररूपं कर्म धात्वर्थे अंतर्भूतम्। यदा कर्मकारकं धात्वर्थे अंतर्भूतं भवति तदा धातुः अकर्मकः। यथा जीव धातुः प्राणकर्मक धारणमर्थः, अतएव अयं धातुः अकर्मकः धात्वर्थ संगृहीत कर्मकत्वेन अकर्मकत्वम्। अतः अत्रापि पुत्रीय धातुः अकर्मकः, अकर्मकत्वात् अत्र कर्मणि लकारो न भवति। अतः पुत्रीयत इति वाक्यात् शाब्दबोधः भवति। पश्यन्तु एकवारम्, एकैकम् अक्षरम् अवश्यम् अवगन्तव्यम्। अत्र पुत्रीय धातुः, पुत्रीय धातोः पुत्रकर्मकेच्छानुकूलः व्यापारः अर्थः। ति प्रत्ययस्य तत्र कर्ता एकत्वं वर्तमानकालः एतत्त्रयम् अर्थः भवति। क्रमेण यदा अन्वयः क्रियते तदा किं भवति? एकत्वं ति प्रत्यार्थे कर्तरि। पुनः ति प्रत्यार्थस्य कर्तुः वृत्तित्व संबंधेन पुत्रकर्मकेच्छानुकूल व्यापारे अन्वयः भवति। वर्तमान कालस्यापि अत्र जः धातुः वर्तते पुत्रीय धातुः, तदर्थे प्रधानीभूते व्यापारे वृत्तित्व संबंधेन अन्वयः भवति। एवंच पुत्रीयत इति वाक्यात् शाब्दबोधः भवति। एकत्व विशिष्टः यः कर्ता तद्वृत्तिः वर्तमानकालवृत्तिः पुत्रकर्मेकेच्छानुकूलः व्यापारः ईदृशः शाब्दबोधः पुत्रीयत इति वाक्यात् जायते। पुनः पुत्रम् इच्छति अस्मादपि वाक्यात् ईदृशः एव बोधः भवति। कीदृशः बोधः? पश्यतु, पुत्रम् इत्यत्र अमपदेन कर्मकारकम् एकत्वम् उच्यते। एवंच एकत्वं पुत्रे अन्वेति। एकत्व विशिष्टः पुत्रः, पुत्रस्य अभेदेन अमर्थ कर्मणि अन्वयः। एवंच एकत्व विशिष्टः यः पुत्रः तदभिन्नं कर्म। पुनः इच्छति इत्यत्र इस धात्वर्थः इच्छानुकूल व्यापारः। तत्र किं भवति? तत्र कर्म पदार्थस्य वृत्तित्व संबंधेन इच्छायाम् अन्वयः। इदानीं प्रश्नः भवितुमर्हति, इच्छा कर्मणि कथं तिष्ठति? पुत्रे तु नास्ति, कर्तरि वर्तते, किन्तु अत्र फलतावच्छेदकः सम्बन्धः विषयता सम्बन्धः। विषयता सम्बन्धेन इच्छारूपं फलं कर्मणि तिष्ठति। अतः अमर्थस्य कर्मकारकस्य वृत्तित्व संबंधेन धात्वर्थे इच्छारूपे फले अन्वयः।
इच्छा रूपस्य फलस्य अनुकूलत्व संबंधेन व्यापारः अन्वयः अस्त्येव। पुनः वर्तमान कालस्य तत्र व्यापारे इच्छानुकूल व्यापारे अन्वयः। पुनः इच्छति इत्यत्र ति प्रत्ययेन कर्ता एकत्वम्, एकत्वं कर्तरि विशेषणं, कर्तुश्च इच्छानुकूल व्यापारे वृत्तित्व संबंधेन विशेषणम्। एवञ्च अर्थः भवति पश्यतु, एकत्व विशिष्टः यः कर्ता तद्वृत्तिः व्यापारः, पुनः वर्तमान काल वृत्तिः व्यापारः, पुनः कीदृशः व्यापारः, इच्छानुकूलः व्यापारः। कीदृशी इच्छा, कर्मनिष्ठा इच्छा, तच्च कर्म कीदृशम्, एकत्व विशिष्ट पुत्राभिन्नं कर्म। आहत्य शाब्दबोधः क्रमेण उच्यते चेत् एवं भवति, एकत्व विशिष्टः यः कर्ता तद्वृत्तिः वर्तमान काल वृत्तिः, पुनः एकत्व विशिष्ट पुत्राभिन्नं यत्कर्म तन्निष्ठ इच्छानुकूलः व्यापारः इति पुत्रम इच्छति इति वाक्यात् शाब्दबोधः जायते। पश्यतु, पुत्रियतिति पदात् यादृशः शाब्दबोधः तादृशः एव शाब्दबोधः पुत्रम इच्छति इति वाक्यात् जायते। इदानीं प्रश्नः अस्ति, पुत्रम इच्छति इत्यर्थे यथा पुत्रियति इति प्रयोगः भवति, आहत्य प्रश्नः पुत्रियति इति प्रयोगे नास्ति, पुत्रीय इत्यत्र क्यच प्रत्ययः भवति। तदवदेव इष्यते पुत्रः इति यदा विग्रहवाक्यं वर्तते अथवा इष्टः पुत्रः इति विग्रहवाक्यं वर्तते, तदा पुत्रियति इति प्रयोगः भवति न वा भवति। पुत्रियति इति वस्तुतः तस्मिन् काले प्रयोगः स्यादिति प्रश्नः नास्ति। यदि इष्यते पुत्रः इत्यर्थे क्यच स्यात् तदा कर्मणि अपि लकारः वक्तुं शक्यते इति शङ्कितुर् अभिप्रायः एवं वर्तते। अतएव भाष्ये पुत्रीय धातोः कर्मणि लकारः भवति न वा इयमेव आदौ चर्चा। अनन्तरं शाब्दबोधस्यापि यत्र चर्चा कृता वर्तते तत्र क्यचि प्रश्नः नास्ति। वस्तुतः इष्यते पुत्रः इत्यर्थे इष्टः पुत्रः इत्यर्थे यदि क्यच भवति तदा कर्मणि लकारस्य आपादनं तत्र प्रश्नकर्त्रा कृतं वर्तते। अस्तु, इदानीं प्रश्नः अस्ति, इष्टः पुत्रः इष्यते पुत्रः इत्यर्थे क्यच भवति न वा। तदा उक्तं भाष्ये भिन्ना पंक्ति वर्तते, तथापि स एव अभिप्रायः। भाष्यकारः वदति, इष्टः पुत्रः इष्यते पुत्रः इत्यर्थे पुत्रियतिति प्रयोगो न भवति भिन्नार्थत्वात्। तत्र पुत्रियति इत्यपि नास्ति, क्यज न भवति इत्येव भाष्ये उक्तं। तथापि अत्र यथा लिखितम्, अतः पश्यन्तु। इदानीं भाष्यकारः वदति, इष्टः पुत्रः इष्यते पुत्रः यदा विग्रहवाक्यं तदा पुत्रियतिति प्रयोगो न भवति। पुत्रम इच्छति इति यदा विग्रहवाक्यं तथा क्यचि सति पुत्रियतिति प्रयोगः भवति, इदम् आयाति। इदानीं प्रश्नः भवति, प्राचीनं प्रति यदि पुत्रम इच्छति इत्यत्रापि व्यापार मुख्य विशेष्यकः कर्म प्रत्ययस्थले इष्यते पुत्रः इत्यत्रापि व्यापार मुख्य विशेष्यकः एव शाब्दबोधः यदि स्यात् तदा अत्र एकार्थकत्वं वर्तते, समानार्थकत्वं वर्तते। समानार्थकत्वात् अत्र कथं क्यच न स्यात्, पुत्रियतिति प्रयोगः स्यात्। भाष्यकारस्तु वदति, भिन्नार्थत्वात् इष्टः पुत्रः इष्यते पुत्रः इत्यर्थे पुत्रियतिति प्रयोगो न भवति, भिन्नार्थत्वम् इति उच्यते। अतः अवश्यमेव कर्तृप्रत्ययस्थले कर्मप्रत्ययस्थले कश्चन भेदः अस्माभिः अंगीकार्यः। कथमत्र भिन्नार्थत्वं, तदा इदमेव अस्माभिः वक्तव्यं, पुत्रियतिति वृत्तिवाक्यात् व्यापारस्य मुख्या विशेष्यता प्रतीयते। यतो हि पुत्रियतिति वाक्यात् अस्माकं बोधः भवति
एकत्व विशिष्टः यः कर्ता तद्वृत्तिः वर्तमानकालवृत्तिः पुत्रकर्मेकेक्षानुकूलः व्यापारः। अतः व्यापार मुख्य विशेष्यकः शाब्दबोधः पुत्रीयतिथि वाक्यात् जायते। इष्यते पुत्रः इति वाक्यात् तादृशः यदि बोधः स्यात् व्यापार मुख्य विशेष्यकः तदा भिन्नार्थत्वं वक्तुं न शक्यते। अतः अवश्यमेव कश्चन भेदः कल्पनीयः। सच भेदः कः वर्तते तदा उच्यते नव्यैः अत्र फल मुख्य विशेष्यकः शाब्दबोधः। किन्तु पुत्रम् इच्छति यदा कर्तृप्रत्ययस्थलं तदा विग्रहवाक्यादपि इच्छानुकूलः व्यापारः व्यापारस्य मुख्या विशेष्यता पुत्रीयतिथि वृत्तेरपि व्यापारस्य मुख्या विशेष्यता प्रतीयते। अतः पुत्रम् इच्छति पुत्रीयति अनयोः समानार्थकत्वम्। अतः पुत्रम् इच्छति इत्यर्थे पुत्रीयतिथि यथा भवति क्यच् प्रत्ययः तथा इष्यते पुत्रः इत्यर्थे अत्र क्यच् न भवति। तत्र भिन्नार्थत्वं फलस्य व्यापारस्य च विशेष विशेषण भावे व्यत्यासेनैव इदानीं भिन्नार्थत्वं कल्पनीयं। तदा तु संगतिर्भवति। पश्यतु इष्यते पुत्रः इत्यत्र कीदृशः बोधः। इष्यते इत्यत्र किमस्ति ते प्रत्ययेन कर्मकारकम् एकत्वं वर्तमानकालः एतत् तृतीयं प्रोच्यते तृतीयम् उपस्थाप्यते। इस धातुना इच्छानुकूलः व्यापारः अत्र नव्यानां मते नास्ति अपितु व्यापारजन्या इच्छा एवं धात्वर्थः भवति। पुनः इदानीं तत्र पुत्रः वर्तते। पुत्रः इत्यत्र सुप्रत्ययः प्रातिपदिकार्थे एकत्वं ब्रूते। अन्वयः कथं भवति अत्र पश्यतु। तत्र एकत्व विशिष्टः यः पुत्रः तस्य प्रथमान्तार्थस्य पुत्रस्य अभेद संबंधेन ते प्रत्यार्थे कर्मकारके अन्वयः एवञ्च अन्वयः भवति। इदानीम् एकत्व विशिष्टः यः पुत्रः तदभिन्नम् एकत्व विशिष्टं यत् कर्म एवं जातं तत्र तन्निष्ठा व्यापारजन्या वर्तमानकालिक व्यापारजन्या इच्छा एवं रूपेण अत्र इच्छा मुख्य विशेष्यकः शाब्दबोधः जायते। किन्तु पुत्रीयतिथि वाक्यात् व्यापार मुख्य विशेष्यकः शाब्दबोधः। अतः अत्र भिन्नार्थत्व कथनं संगतं भवति। यतो हि वृत्तिविग्रहयोः समानार्थकत्वं सर्वथा समानार्थकत्वं विशेष्य विशेषण भावस्य व्यत्यासः नव्यैः नाङ्गीक्रियते प्रातिपदिकार्थ सूत्र पाठनावसरे अस्माभिः प्रतिपादितम्। अतः अत्र विशेष्य विशेषण भावकृत व्यत्यासः उभयत्र वर्तते। एकत्र व्यापारस्य प्राधान्यं कुत्र वृत्तौ व्यापारस्य प्राधान्यं विग्रहे फलस्य प्राधान्यम्। अतः वृत्ति विग्रहयोः समानार्थकत्वं नास्तीति कृत्वा इष्यते पुत्रः इत्यर्थे पुत्रीयतिथि प्रयोगः न भवति इति भाष्यं संगतं भवति। इदमेव भाष्यम् अंगीकृत्य नव्याः प्राचीनं प्रति आक्षिपन्ति यद्भवद्भिः कर्म प्रत्ययस्थलेपि व्यापार मुख्य विशेष्यकः एव शाब्दबोधः अंगीकृतः स शाब्दबोधः भाष्य विरुद्धः। यदि समानः शाब्दबोधः स्यात् तर्हि इष्टः पुत्रः इष्यते पुत्रः इत्यर्थे पुत्रीयतिथि प्रयोगो न भवति भिन्नार्थत्वात् इति भाष्यकृतः कथनं युक्तं न भवेत्। अतः तद्भाष्य प्रामाण्यात् कर्तृप्रत्ययस्थले कर्म प्रत्ययस्थले कश्चन विशेषः वक्तव्यः। स च विशेषः कः विशेष्य विशेषण भावकृतः एव विशेषः अर्थात कर्तृप्रत्ययस्थले व्यापार मुख्य विशेष्यकः शाब्दबोधः कर्म प्रत्ययस्थले फल मुख्य विशेष्यकः शाब्दबोधः। समानार्थकत्वं भवतां मनसि आगच्छति यदा कदा। किन्नाम समानार्थकत्वं? समानार्थकत्वं नाम तत्र समान विशेष्यक बोधजनकत्वं।
यथा प्रतिपादितम् ईदृशे स्थले तर्हि कर्म प्रत्ययस्थले फलमुख्य विशेष्यक शाब्दबोध प्रयोजकत्वं कर्तृप्रत्ययस्थले यत्र वृत्तिः वर्तते तत्र व्यापार मुख्य विशेष्यक शाब्दबोध प्रयोजकत्वम् अतः समान विशेष्यक शाब्दबोध प्रयोजकत्वम् अत्र नास्तीति कृत्वा इष्यते पुत्रः इत्यर्थे पुत्रीयतिथि प्रयोगो न भवति। पुत्रम् इच्छतीति विग्रहे तु भवति। यतो हि अत्रापि व्यापार मुख्य विशेष्यक शाब्दबोध प्रयोजकत्वं पुत्रीयतीत्यत्रापि व्यापार मुख्य विशेष्यक शाब्दबोध प्रयोजकत्वम् अंगीक्रियते। किंच अन्यदपि किमस्ति प्राचां मते अर्धजरतीयत्वमपि अस्ति। यथा सर्वत्र धात्वर्थे व्यापारः एव प्रधानं भवेत् तदा कथंचित् इयं कल्पना कर्तुं शक्यते, किन्तु तन्मते कृतप्रत्ययस्थले अगत्या धात्वर्थे फलस्य प्राधान्यम् अंगीकार्यमेव। यथा पक्वः तण्डुलः इत्यत्र कथं शाब्दबोधः तन्मते भवेत्? यदि भवता विक्लित्तिजनकः व्यापारः पचधातुना उच्यते तदा अर्थः भवति विक्लित्तिजनक व्यापाराश्रयः। तर्हि विक्लित्तिजनक व्यापाराश्रयः तण्डुलस्तु नास्ति। तण्डुलस्तावत् विक्लित्तिरूप फलाश्रयः अतएव कर्मकारकम्। एतावता विशेष्य विशेषण भावस्य धात्वर्थ विषये कृत प्रत्ययस्थले प्राचीनैरपि अवश्यम् अंगीकार्यं भवति। प्राचीनयेपि पक्वः तण्डुलः इत्यत्र पचधातुना व्यापारजन्या विक्लितिः अयमेव अर्थः अंगीक्रियते। तस्याः विक्लितेः कर्मणि आश्रये अन्वयः प्रत्यार्थस्य आश्रयस्य तण्डुल पदार्थे अन्वयः एवंच पक्वः तण्डुलः इति वाक्यात् तैरपि व्यापारजन्य विक्लित्याश्रया अभिन्नः तण्डुलः ईदृशः शाब्दबोधः अंगीक्रियते। अतएव शब्दकौस्तुभे पक्वः तण्डुलः इति प्रयोगमादाय भट्टोजी दीक्षितेनापि उक्तमस्ति विशेष्य विशेषण भावस्य वैपरीत्यं फलस्य प्राधान्यं कृत प्रत्ययस्थले तैरपि अंगीकृतं किंच इदं भाष्यमपि मानमस्तीति कृत्वा अस्माभिः कर्तृप्रत्ययस्थले धात्वर्थ विषये व्यापारस्य प्रधानता कर्म प्रत्ययस्थले धात्वर्थ विषये फलस्य प्राधान्यम् अवश्यम् अंगीकार्यम्। अतएव एवमेव इत्यस्य व्याख्यानं व्यापार मुख्य विशेष्यकः एव शाब्दबोधः इति नास्ति, अपितु कर्तृप्रत्ययस्थले व्यापार मुख्य विशेष्यकः शाब्दबोधः कर्म प्रत्ययस्थले तत्र फल मुख्य विशेष्यकः शाब्दबोधः। एकम् इदानीं विशेषः कश्चन विचारः कार्यः। अयं विचारः सर्वैः ज्ञायते, येषां सामान्यं ज्ञानं नास्ति तेषां कृते भवति। इतः अग्रे किञ्चित् चलामः। एकः सामान्य नियमः वर्तते, एवं करणे अन्यः अपि लाभः वर्तते। भैरवीकारेण स लाभः प्रोक्तः। किं भवति? सामान्यतः प्रत्यार्थस्य प्रकृत्यर्थ प्रधानीभूते अर्थे अन्वयः भवति। प्रकृत्यर्थ विशेष्यान्वयित्वं प्रत्यार्थस्य इति सामान्यतः अस्माभिः अवलोक्यते। अस्य नियमस्यापि रक्षणं भवति। कुत्र? फलमुख्य विशेष्यक शाब्दबोधः अंगीकारे। अन्यथा यदि एवं नांगीक्रियते तदा किं भवति? अत्र तण्डुलः पच्यते इत्यत्र विक्लितिः तावत् प्राचां मते अप्राधान्येन उपस्थिता भवति। अर्थात् प्रकृत्यर्थ विशेष्यभूतः अर्थः तत्र फलं न भवति। अथापि ते प्रत्यार्थस्य कर्मकारकस्य अप्रधानीभूते प्रकृत्यर्थे प्रत्यार्थस्य अन्वयः करणीयः भवति। किन्तु यदा अस्माभिः कर्म प्रत्ययस्थले फलमुख्य विशेष्यकः शाब्दबोधः अंगीक्रियते तदा पक्वः पच्यते इत्यादिषु कर्म प्रत्ययस्थलेषु प्रकृत्यर्थः विशेष्यः फलमेव भवति। तस्मिन्
विशेष्य भूते प्रकृत्यर्थे प्रत्यार्थस्य कर्मणः अन्वयः तदा प्रकृत्यर्थ विशेष्या अन्वयित्वं प्रत्यार्थस्य अयं यः सामान्य नियमः तस्य नियमस्य तत्र रक्षणं भवति। अतः अवश्यम् अस्माभिः अन्यापि इयं युक्तिः वर्तते यत् कर्म प्रत्ययस्थले अस्माभिः धात्वर्थ विषये फलस्य प्राधान्यम् अंगीकार्यम्। इदानीम् अग्रेपि अन्येपि केचन विषयाः अत्र सन्ति अवश्यम् इदानीं निरूपणीयाः। अत्र एतस्मिन् भाष्य सन्दर्भे यदा अस्माभिः अध्ययनं कृतम् अध्ययनकाले तत्र गुरुभिः अन्यैः प्रोक्तमासीत् प्राचीनानां मतस्यापि संगतिः वक्तुं शक्यते। कथं वक्तुं शक्यते? भिन्नार्थत्वं प्रतिपादयितुं शक्यते। धात्वर्थस्य व्यापारस्य कर्म प्रत्ययस्थले विशेष्यत्वाङ्गीकारेपि भिन्नार्थत्वं प्रतिपादयितुं शक्यं। कथं? तदा क्वचित् परम्परायां श्रुतं मया इष्यते पुत्रः इत्यत्र प्रत्यार्थः संख्या कर्मणि अन्वेति, पुत्रम् इच्छति पुत्रीयति इत्यादिषु तिङ् प्रत्यार्थः संख्या कर्तरि अन्वेति। अतः ईदृशस्य अन्वयस्य वैलक्षण्यम् आदाय भिन्नार्थत्वं भाष्ये प्रतिपादितं वर्तते, न तु फलस्य व्यापारस्य च विशेष्य विशेषण भाव वैपरीत्यमादाय। यतो हि इष्यते कर्म प्रत्ययस्थले ते प्रत्यार्थस्य संख्यायाः कर्मकारकी अन्वयः, कर्तृप्रत्ययस्थले अत्र किं भवति? ति प्रत्यार्थस्य संख्यायाः कर्तरि अन्वयः। अतः संख्या अन्वयम् आदाय यद वैलक्षण्यं तद वैलक्षण्यानुरोधेन भिन्नार्थत्वं भाष्यकृता प्रतिपादितं। तत्र एकस्मिन् दिने मया उक्तमपि तादृशं वैलक्षण्यं वक्तुं न शक्यते। इष्यते पुत्रः इदमेव उदाहरणं भाष्यकृता न दत्तम्, अपितु भाष्यकृता इष्टः पुत्रः इदमपि उदाहरणं दत्तम्। इष्टः पुत्रः इत्यत्र संख्या अन्वयस्य विषयः नास्ति। इष्टः इत्यत्र इस धातोः विधीयमानः कर्मणि यः तप्रत्ययः तेन तप्रत्ययेन कर्म मात्रमुच्यते, संख्यायाः अभिधानं नास्ति। अतः संख्यान्वयम् आदाय तादृशम् अस्माभिः वक्तुं न शक्यते। इदं प्रतिपादितम्। अतः एतावता संख्यान्वयम् आदाय वैलक्षण्यं वक्तुं न शक्यते। अतः वैलक्षण्य संपादनाय कर्तृप्रत्ययस्थले व्यापारस्य विशेष्यत्वं, कर्म प्रत्ययस्थले फलस्य विशेष्यत्वम् अंगीकार्यम् इति बहुधा अस्माभिः श्रुतं। किन्तु इदम् आपाततः रमणीयं, वस्तुतः रमणीयं नास्ति। कुतः? भो, यदा अस्माभिः विचारः क्रियते तदा इष्यते पुत्रः पुत्रम् इच्छति पुत्रीयति इति सर्वम् अवलोक्यते। तथा नास्ति भो। अत्र भैरवीकारेण बहु सम्यक् प्रतिपादनं कृतं, भवता द्रष्टुमपि शक्यते। पश्यन्तु, वस्तुतः अत्र वृत्तिः पुत्रीयति इति वाक्यं नास्ति। अत्र वृत्तिस्तावत् त्यजन्ता पंक्तिरपि तत्र लिखिता। कुतः? एकस्य कस्यचित् अन्यस्यापि आशंका आसीत्। कीदृशी आशंका तदहं वदामि। भवन्तः विद्वांसः सर्वेपि सन्ति। तत्र किमस्ति? ते वदन्ति एवमपि भिन्नार्थत्वं वक्तुं शक्यते। कीदृशं भिन्नार्थत्वं? पश्यतु, पुत्रीयति पुत्रम् इच्छति इत्यत्र यः शाब्दबोधः भवति तस्मिन् शाब्दबोधे विषयता त्रिषु वर्तते। अर्थात् पुत्रीयति इत्यत्र कर्तुः प्रतीतिः, पुत्ररूपस्य कर्मणः प्रतीतिः, पुनः क्यच प्रत्ययेन इच्छायाः प्रतीतिः।
अतः पुत्रीयतिति वाक्यजन्यः यः शाब्दबोधः तादृश शाब्दबोध विषयः कर्ता कर्मकारकम् इच्छा तृतीयं भवति। एवमेव पुत्रम् इच्छति इत्यत्रापि पश्यतु। पुत्रम् इच्छति इति कथने तत्र कर्ता इच्छा पुनश्च पुत्ररूपं कर्मकारकम् एतत् तृतीयं शाब्दबोध विषयः भवति। अतः अत्र समानार्थकत्वं वर्तते। किन्तु इष्यते पुत्रः इष्टः पुत्रः इति द्विविधाद् वाक्यात् यः शाब्दबोधः अस्माभिः अनुभूयते तस्मिन् शाब्दबोधे कर्तुः शाब्दबोध विषयता नास्ति। पश्यतु, पुत्रीयतीत्यत्रापि वृत्तौ कर्तुः शाब्दबोध विषयता, पुत्रम् इच्छति इति विग्रहेपि कर्तुः शाब्दबोध विषयता। अतः समानार्थकत्वं वर्तते। इष्टः पुत्रः इष्यते पुत्रः उभयत्रापि कर्मणि प्रत्ययस्य सत्वात् कर्तुः शाब्दबोध विषयता एव नास्ति। अतः ईदृशं वैलक्षण्यम् आदाय भिन्नार्थत्वं भाष्यकृता प्रतिपादितम् इत्यपि प्राचीनाः वदन्ति। किन्तु एवं वक्तुं न शक्यते। सम्यक् प्रतिपादनं भैरवीकारेण कृतं। किमस्ति? सः वदति अत्र वृत्तिः त्यजन्ता न तु अत्र वृत्तिः तिगन्ता। पुत्रीयति एतावत् पर्यन्तं वृत्तिः नास्ति, तत्र स्नाद्यन्त धातुरेव वृत्तिः। अतः वृत्तित्वं कुत्र अस्ति? पश्यतु, पुत्रीय इत्यत्र। पुत्रीय एतावन् मात्रं वृत्तिपदवाच्यम्। पुत्रीयतिति तु अगत्य अस्माभिः वक्तव्यं। यतो हि केवलस्य पुत्रीय इति धातोः प्रयोगः अस्माभिः कर्तुं न शक्यते इति कृत्वा पुत्रीयतिति सर्वदा उच्यते। किन्तु अत्र वृत्तिः त्यजन्ता पुत्रीय इति वर्तते। तस्यां वृत्तौ यदा शाब्दबोधः भवति तदा बोधः तावन्मात्रं पुत्रकर्मकेच्छानुकूलः व्यापारः। पुत्रीय इत्यस्याः वृत्तेः बोधः यदा भवति तदा बोधः भवति पुत्रकर्मकेच्छानुकूलः व्यापारः, न तु तत्र कर्ता प्रतीयते। तथैव वस्तुतः यद् विग्रहवाक्यं पुत्र अम इस यः समुदायः पुत्र अम इस इत्यत्रापि पश्यतु। पुत्र अम इत्यनेन पुत्र रूपं कर्मकारकम् इस धातुना इच्छानुकूलः व्यापारः। अत्रापि इच्छत् इत्यत्र अगत्या प्रयोगः। यतो हि केवलस्य इस धातोः प्रयोगः कर्तुं न शक्यते। अतः अत्रापि कर्तुः प्रतीतिर्नास्ति। वस्तुतः पुत्रीय इति या वृत्तिः त्यजन्ता तज्जन्यः यः शाब्दबोधः तस्मिन् शाब्दबोधे कर्तुः विषयता एव नास्ति। पुनः पुत्र अम इस इति समुदिते विग्रहवाक्येपि कर्तुः विषयता नास्ति। इष्यते पुत्रः इत्यत्रापि यदि कर्तुः शाब्दबोध विषयता नास्ति तर्हि कर्तारं गृहीत्वा शाब्दबोधस्य वैलक्षण्यम् अस्माभिः प्रतिपादयितुं न शक्यते। एतावता किं भवति? यतः वृत्तिः त्यजन्ता पुत्रीय इति, अतः अत्र कर्ता विषयः नास्ति। अतः कर्ता अत्र अधिकः प्रतीयते। इष्यते पुत्रः इष्टः पुत्रः इत्यत्र कर्तुः प्रतीतिर्नास्ति, शाब्दबोध विषयता नास्ति। अतः कर्तृरूपम् अधिकम् अर्थम् आदाय भिन्नार्थत्व प्रतिपादनं यदस्माभिः भवद्भिः अन्यैर्वा क्रियते तत्संगतं नास्ति। एतावता इष्यते पुत्रः पुत्रीयति इत्यत्र यदि वैलक्षण्यं प्रतिपादनीयं तर्हि कर्तारम् अन्तरा एव प्रतिपादनीयं। तद्वैलक्षण्यं तदा एव संगच्छते यदा अस्माभिः तत्र फलमुख्य विशेषकः शाब्दबोधः फलस्य प्राधान्यम्, अत्र तु व्यापारस्य प्राधान्यम् ईदृशः
भेदः यावत् पर्यन्तम् अस्माभिः नाङ्गीक्रियते तावत् पर्यन्तम् अत्र वैलक्षण्यं प्रतिपादयितुं न शक्यते। अतएव अत्र परम्परायां या शंका समाधानञ्च अस्माभिरपि बहुत्र दत्तमासीत् तन्न युक्तं। कुतः? इदानीं पश्यतु, ति प्रत्ययेन यदेकत्वं प्रतीयते यश्च कर्ता प्रतीयते उभयोः वृत्तौ प्रवेशः एव नास्ति। यदि प्रवेशः नास्ति तदा कर्तारमादाय संख्यान्वयं वा आदाय वैलक्षण्यं प्रतिपादयितुं न शक्यते। अतएव अस्माभिः यद् नव्यानां मतम् उच्यते वस्तुतः तद्भाष्यं तदा एव संगतं भवति यदा अस्माभिः नव्यानां मतम् अङ्गीक्रियते। व्यापार मुख्य विशेष्यकः शाब्दबोधः कर्म प्रत्ययस्थले अङ्गीक्रियते तदा भिन्नार्थत्व प्रतिपादनं दुःसकम् इति भाति। अतएव भवतां कृते पुनरेकवारं वच्मि, तत्र कर्तृप्रत्ययस्थले संख्यान्वयमादाय अथवा अधिकं कर्तारं गृहीत्वा अत्र शाब्दबोधस्य भिन्नार्थत्व प्रतिपादनस्य युक्तता अस्माभिः नैव प्रतीयते। अयं सर्वोऽपि विषयः अत्र क्रमेण द्रष्टुं शक्यते। पुनः एवञ्च इदं सिद्धं भवति यदुक्तं भाष्यकृता इष्टः पुत्रः इष्यते पुत्रः इत्यर्थे पुत्रियतिथि प्रयोगो न भवति। कुतः? भिन्नार्थत्वात्। तर्हि इदानीं भिन्नार्थत्वं व्यापार मुख्य विशेष्यकं शाब्दबोधम् अङ्गीकृत्येव वक्तुं शक्यते। यत्तु अस्माभिः अन्येन वा संख्यान्वयम् आदाय कर्तुः बोधम् आदाय वा वैलक्षण्यं प्रतिपादितं तत्सर्वं सूक्ष्मदृष्ट्या भैरवीटीकायां खण्डनं कृतम्। इदानीं केचन दोषाः अपि अवश्यं विचारपथम् आयान्ति। के दोषाः सन्ति? तत्र एवं भवति, अत्र प्रायेण भवद्भिः श्रुतं दृष्टं, मयापि प्रसङ्गादुच्यते। एकः दोषः अयम् आयाति, यदा अस्माभिः व्यापार मुख्य विशेष्यकः शाब्दबोधः अङ्गीक्रियते तदा कालान्वयः प्रधानीभूते धात्वर्थे वक्तुं शक्यते। कर्तृप्रत्ययस्थले कर्मप्रत्ययस्थले उभयत्रापि। किन्तु यदि नव्यैः कर्मप्रत्ययस्थले फलमुख्यविशेष्यकः शाब्दबोधः अङ्गीक्रियते तदा धात्वर्थे प्रकृत्यर्थे फलस्य प्राधान्यात् फले एव कालान्वयः स्यात्। इदं दूषणम् आयाति। तत्समाधानाय नव्याः वदन्ति एवं नास्ति, सर्वत्र प्रधानीभूते कालान्वयः इति नास्ति। वस्तुतः अन्वये मुख्यं कारणं भवति आकाङ्क्षा। ययोः पदार्थयोः परस्परम् आकाङ्क्षा भवति, नियमतः आकाङ्क्षा भवति। गौणीभूतेऽपि पदार्थे तत्र अन्वयः अवश्यं वाच्यः। तर्हि क्रिया कालम् अपेक्षते, कालश्च क्रियाम् अपेक्षते। उभयोः साकाङ्क्षत्वात् सर्वदा कालस्य क्रियायाम् अर्थात् व्यापारे अन्वयः। सच व्यापारः कर्तृप्रत्ययस्थले प्रधानीभूतः स्यात्, कर्मप्रत्ययस्थले अप्रधानीभूतो वा स्यात्। नित्यसाकाङ्क्षत्वात् तत्र व्यापारे एव कालान्वयः। तत्र शिष्टोक्तिरपि प्रमाणं वर्तते। क्रियाभेदाय कालस्तु संख्या सर्वस्यापि भेदिका। अतः इदानीं किं भवति, क्रियाभेदाय इत्यत्र तु फलपरः क्रियाशब्दः नास्ति, अपि तु तत्र व्यापारपरः एव क्रियाशब्दः। अतः अनया युक्तया कालस्य सर्वदा व्यापारे अन्वयः। व्यापारस्य प्राधान्यं भवेत् अप्राधान्यं वा भवेत्। अन्यदपि एकं महद्दूषणं प्राचीनैः दीयते। ते वदन्ति पचति पस्य इति वाक्यस्य प्रामाण्यं सर्वैः वैयाकरणैः अङ्गीक्रियते। कथं? पचति पस्य, पचति इत्यत्र मुख्यः व्यापारः वर्तते। एवञ्च तत्र यदा
मुख्यः व्यापारः वर्तते पाकक्रिया, तं व्यापारं द्रष्टुम् अस्माभिः पचति पस्य इति प्रयोगः भवति। पच्यते पस्य इति प्रयोगः भवति न वा? प्राचीनाः वदन्ति व्यापार कर्मक दर्शन बोधाय पचति पस्य इत्यपि प्रयोगः भवति। पुनश्च व्यापार कर्मक दर्शन बोधनाय पच्यते पस्य इदमपि वाक्यं प्रयुज्यते। किन्तु इदानीं नव्यानां मते अस्य संगतिर्न भवति। कुतः? तत्र कर्तृप्रत्ययस्थले पचति पस्य इत्यत्र प्राधान्यं व्यापारस्य, अतः एककर्तृक विक्लित्यनुकूल व्यापार कर्मकं दर्शनम् इति बोधः तत्र भवति। पचति पस्य इत्यत्र। पच्यते पस्य इत्यत्र यदि व्यापारस्य प्राधान्यं नाङ्गीक्रियते नव्यैः, फलस्य प्राधान्यम् उच्यते, तदा अत्र प्रयोगः कथं स्यात्? यतो हि व्यापारस्तावत् फले विशेषणतया अन्वितः, एकत्र विशेषणतया अन्वितस्य पुनः दर्शनक्रियायां कर्मत्वसम्बन्धेन अन्वयः भवितुं नार्हति। अतः विक्लित्यनुकूल व्यापार कर्मक दर्शन बोधेच्छया पच्यते पस्य इति प्रयोगस्य अनापत्तिः प्रदर्श्यते प्राचीनैः। नव्याः वदन्ति इयम् अनापत्तिः नास्ति अपितु इष्टापत्तिः। वस्तुतः इदं वाक्यम् एतदर्थं नैव प्रयुज्यते। यथा पचति पस्य इति प्रयोगः भवति पाककर्मक दर्शनबोधनाय, तथैव पाककर्मक दर्शनबोधनाय पच्यते पस्य इति वाक्यप्रयोगः नैव भवति। अतः इयम् अनापत्तिर्नास्ति अपितु इष्टापत्तिरेव। पुनः बीच में नहीं बोली, आपसे बोला है ना 9 बजे के कोई बात नहीं करी। एवं तत्र पश्यतु एकम अन्यदपि दूषणं दीयते। किं दूषणं? सर्वं दूषणं तत्र तत्र टीकायां प्रदत्तं, किन्तु भवतां दृष्टिः तत्रापि भवेत् इति धिया अस्माभिः उच्यते। तत्र एकं लक्षणमस्ति, सामान्यलक्षणं। प्रधानीभूत धात्वर्थाश्रयत्वं कर्तृत्वम् इति कर्तुः लक्षणं प्रतिपादितं विद्यते। इदानीं कर्म प्रत्ययस्थले फलस्य प्राधान्यं यदा अस्माभिः अङ्गीक्रियते तदा देवदत्तेन तण्डुलः पच्यते इत्यत्र प्रधानीभूतः धात्वर्थः तत्र फलं भवति। तादृश प्रधानीभूत धात्वर्थाश्रयत्वं तण्डुले वर्तते, देवदत्ते नास्ति। अतः कर्तुर्लक्षणस्य तत्र अतिव्याप्तिः। इयम् अतिव्याप्तिः प्राचीनैः दत्ता वर्तते। तत्रापि नव्याः वदन्ति यथा लक्षणं भवद्भिः ज्ञायतेव, अस्माभिः लः कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रेण कर्मणि लकार विधान सामर्थ्यात् कर्तृसंविभ्यारे इति विशेषणं दीयते। एवञ्च कर्तृसंविभ्यारे प्रधानीभूत धात्वर्थाश्रयत्वम् इति लक्षणं यदा क्रियते तदा अतिव्याप्तिर्नास्ति। अतः कर्म प्रत्ययस्थलम् आदाय अस्माभिः कर्तृलक्षणे प्राधान्यं नैव अन्वेषणीयम्, अपितु कर्तृप्रत्यय संविभ्यारे प्रधानीभूतः धात्वर्थः तदाश्रयः एव कर्ता। तत्र च प्रधानः फलं न भवति, अपितु व्यापारः एव प्रधानं। तादृश प्रधानीभूत धात्वर्थाश्रयत्वं देवदत्ते कर्तृत्वं संगच्छते, अतएव तत्र तृतीया उत्पद्यते। एवं विधानि दूषणानि यानि फलविशेष्यक शाब्दबोधांगीकारे तत्र प्राचीनैः दत्तानि तेषां समेषां दूषणानां नव्यैः समाधानं दत्तं वर्तते। किन्तु अत्रत्यं यद् भाष्यमस्ति तस्य भाष्यस्य अन्यथा उपपादनं
यथा यथा प्राचीनाः कुर्वन्ति प्राचीनानुयायिनः कुर्वन्ति तत्प्रायेण संगतं न भाति। यावत्पर्यन्तम् अस्माभिः कर्मप्रत्यस्थले फलस्य प्राधान्यं नाङ्गीक्रियते तावत्पर्यन्तं सुप आत्मनः क्यच् इति सूत्रस्थस्य भाष्यस्य अन्येन प्रकारेण संगतिः नैव प्रतीयते। तदेव अत्र उक्तम्। अतएव सुप आत्मनः इति सूत्रे भाष्यम् इष्यते पुत्र इत्यर्थे पुत्रियतिथि न प्रयोगो भिन्नार्थत्वादिति। यदा अत्र कैयट वचनमपि प्रमाणरूपेण प्रदर्शयति। यद्यपि इदं भवतां पुरतः मे निवेदनं, यदा यदा येभिः ग्रंथकारैः व्याख्याकृतिभिः भाष्यवचनं कैयटवचनम् उच्यते अवश्यं तत्रत्यं भाष्यं भवता द्रष्टव्यं। यद्यपि यादृशं कैयटवचनं तादृशमेव अत्र कैयटवचनं, किन्तु एकं पदं त्यक्तं। किमर्थं त्यक्तं तस्यापि कारणं। तत्पदं व्याख्यासापेक्षमासीत्, अतएव हरिदीक्षितेन तत्पदम् अत्र त्यक्तं वर्तते। अत्र अहं वदामि किं तत्र पदमस्ति। अत्र पूर्वं तु ग्रन्थानुगुणमुच्यते। यदा क्रियाफलस्य प्राधान्यं प्रतिपिपादयिसितं तदा वाक्यमेव व्यापारप्राधान्ये तु क्यजिति कैयटश्च। भाष्यमपि मानं कैयटः अपि प्रमाणं। कैयटः अपि वदति यदा क्रियाफलस्य प्राधान्यं प्रतिपादनीयं प्रतिपिपादयिसितं प्रतिपादनस्य इच्छा वर्तते तदा वाक्यमेव। पश्यतु, क्रियाफलस्य प्राधान्यम् अर्थात् कर्म प्रत्यस्थले व्यापारस्य प्राधान्यं न भवति। इष्टः पुत्रः इष्यते पुत्रः इत्यत्र क्रियाफलस्य प्राधान्यं स्वयमेव कैयटः तत्र वदति। यदा पुत्रम् इच्छति इत्यत्र व्यापारस्य प्राधान्यं चिकीर्षितं तदा त्यजन्ता वृत्तिः पुत्रीय इति वृत्तिः जायते। यदा फलस्य प्राधान्यं तदा वृत्तिर्न भवति। वस्तुतः तत्र कैयटे यथा लिखितं क्रियाफलस्य, अग्रे तत्र पदमस्ति कर्मणः। क्रियाफलस्य कर्मणः प्राधान्यं तस्य अन्वयः न भवति। यद्यपि उद्योतकारेण तत्र अन्वयः कृतः। कर्मणः इत्यस्य कर्मसंज्ञा प्रयोजकस्य क्रियाफलस्य यदा प्राधान्यं चिकीर्षितं तदा वाक्यमेव। अतः यादृशी आन्पूर्वी अत्र कैयटवचनस्य दत्ता वस्तुतः न्यूना सा आन्पूर्वी। तत्र कैयटवचनेपि किञ्चित् अधिकं पदं मूलग्रन्थे वर्तते। अतः समूलग्रन्थः भवद्भिः अवश्यं द्रष्टव्यः। अतः कैयटः अपि अत्र प्रमाणं वर्तते, किन्तु इदं प्रमाणं वस्तुतः कैयटस्य यद् वचनं दत्तं तद्वचनं प्रतीकान्तरे कैयटेन प्रतिपादितं। तत्र भिन्नार्थत्व प्रतिपादनावसरे इदं वचनं कैयटेन न प्रतिपादितं। तत्र एकं कुत्र अस्ति, केवलम् इदम् उक्त्वा अहं विरमामि, यतोहि कालः भवति, किन्तु श्रोतव्यं, प्रसङ्गः अस्ति। तत्र मूले शङ्का कृता, भाष्यकृता पूर्वम्, इष्टः पुत्रः इष्यते पुत्रः इत्यत्र क्यच भवति न भवति, तदा उत्तरं दत्तं न भवति। स्वशब्देन उक्तत्वात् इति समाधानं भाष्ये मूले वर्तते। को अभिप्रायः स्वशब्देन उक्तत्वात्, तदा अस्य अभिप्रायः वर्तते स्वशब्देन। अत्र स्वशब्देन कर्मत्वं ग्राह्यम्। शब्दः वर्तते अर्थात् वाचकः। स्वशब्देन अर्थात् कर्मत्ववाचकेन कर्मणः उक्तत्वात् अत्र क्यच न भवति। अस्य को अभिप्रायः? सुप आत्मनः क्यच इति सूत्रस्य अर्थः भवति कर्मत्ववाचकात् समर्थात् सुबन्तात् क्यच प्रत्ययः। कर्मत्ववाचकं यदा प्रातिपदिकं
तत्प्रकृतिकं यदा सुबन्तं तदा क्यज भवति इति सूत्रार्थः भाष्यकृता अंगीकृतः। अंगीकृते अस्मिन् अर्थे पश्यतु, पुत्रम इच्छति, इच्छति इत्यत्र ति प्रत्ययः कर्तरि वर्तते, अतः कर्मत्वम् अनुक्तम्। यदा कर्मत्वम् अनुक्तं भवति तदा उद्भूते कर्मत्वशक्तौ प्रातिपदिकस्य शक्तिर्भवति, अतः कर्मत्ववाचकं पुत्रेति प्रातिपदिकम्। तत्प्रकृतिकात् पुत्र अम इति सुबन्तात् क्यच जायते। इष्यते पुत्रः, इष्टः पुत्रः, अत्र पुत्र शब्दः कर्मत्ववाचकं नास्ति। कुतः? स्वशब्देन उक्तत्वात्। पश्यन्तु, इष्टः इत्यत्र तप्रत्ययः कर्मणि वर्तते, अतः स्वं कर्मत्वं, तद्वाचकः शब्दः तप्रत्ययः, तेन तप्रत्ययेन कर्मत्वस्य उक्तत्वात् कर्मत्ववाचकं पुत्रेति प्रातिपदिकं न भवति, अपितु प्रातिपदिकार्थमात्रे वृत्तिः। अतः कर्मत्ववाचकत्वाभावात् पुत्रः इत्यत्र क्यच प्रत्ययो न भवति इति समाधानं दत्तम्। तत्र प्रतीकं मूले यदुक्तमासीत् स्वशब्देन उक्तत्वात्, एतद् घटक स्वशब्देन इति प्रतीकम् आदाय कैयटेन तत्र वर्णितमस्ति। भिन्नार्थत्वबोधकम् इदं वचनं दत्तम्, किन्तु अग्रे पुनः यदा भिन्नार्थत्वप्रतिपादकं भाष्यवचनमस्ति तदस्ति इह भवन्तः तावदाहुः न भवितव्यं, किं कारणं? समानार्थेन वाक्येन भवितव्यं प्रत्यांतेन च इदं वर्तते। अग्रे भिन्नार्थत्वप्रतिपादकं तस्मिन् प्रतीके इदं वचनं नास्ति। यद्यपि प्रतीकान्तरे प्रसंगवशात् भिन्नार्थत्वप्रतिपादकम् इदं वचनं दत्तमस्ति, किन्तु इदं वचनं तत्रापि नेयं, तत्र संघटते। वस्तुतः स्वशब्देन उक्तत्वात् इति प्रतीकम् आदाय यत्र कैयटेन इदम् उक्तं भिन्नार्थत्वप्रतिपादकं वचनं, वस्तुतः अत्र आवश्यकता नास्ति। अत्र कथनं प्रसंगतः कथनमस्ति, वस्तुतः इह तत्र भवन्तः यत्र वृत्तिविग्रहयोः भिन्नार्थत्वप्रतिपादितं भाष्यकृता तत्रैव इदं कैयटवचनं वर्णनीयम् इति हरिदीक्षितः वदति। तत्रैव अस्य आवश्यकता वर्तते। तदेव अत्र प्रतिपादयति। यद्यपि अयम् अर्थः प्रतीकान्तरे अर्थात् स्वशब्देन उक्तत्वात् एतत् घटक स्वशब्देन इति प्रतीकम् आदाय इदम् उक्तम्, किन्तु इदम् अत्रापि आनेयं, वस्तुतः अत्रापि आनेयम्, अत्रैव आनेयम् इति वदति। यत्र कैयटेन उक्तं तत्र कथनं प्रासंगिकम्। अतः यद्यपि अयम् अर्थः प्रतीकान्तरे कैयटेन उक्तः, तथापि अत्रापि स एव अर्थः उचितः, अथवा अत्रैव वा। वस्तुतः यत्र भिन्नार्थत्वप्रतिपादनं कृतं भाष्यकृता तत्रैव इदं वचनं नेयं वर्तते कैयटस्य, तत्रैव दातव्यम्। अद्य इदानीमेव उक्त्वा अहं विरमामि। भवन्तः अत्र आगच्छन्ति, शृण्वन्ति इति महत्प्रमोदस्थानम्। अस्तु।